Keep your spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Oh. ओम श्री गणेशाय नमः। ओम श्री सरस्वत्यै नमः। ओम श्री गुरुभ्यो नमः। समस्त जन कल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरं यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांशहस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यं प्राणान्नमो भगवते पुरुषाय तुभ्यम् ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ईश्वरः परमः कृष्णः सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्दः सर्वकारणकारणम् कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे पृथासुतं सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। रमापतिपदां भोज परिस्फुरति मानसं सेनापतिमहं वन्दे विश्वक्सेनं निरन्तरम् प्रह्लाद नारद पराशर पुण्डरीक व्यासंबरीश शुक शौनक भीष्मदाल्भ्यान् रुक्माङ्गदार्जुन वसिष्ठ विभीषणादीन् पुण्यानिमान् परम भागवतान् स्मरामि। ॐ नमो भगवते वासुदेवाय। जन्माद्यस्य यतोऽन्वयादितरतः चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदा यथा विनिमयः यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमः निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते त्रिकृतिभुवि शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवत रसमालयम् पिबत भागवतं रसमालयम् मुहुरहो रसिका भुवि भावुकाः यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरह कातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितितीर्षतान्तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यम् तं व्याससूनुमुपयामि गुरुं मुनीनां नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये यस्य भगवताख्या सर्वेषां भक्तिदानृणां स एव करुणासिन्धुः बोधितात्मा गुरुर्मम तस्मै श्रीवासुदेवाय धरणीसुररूपिणे गुरुवायुपुरेशाय
तुभ्यं श्रीगुरवे नमः। शङ्खचक्रगदा पद्मधारिणे गुरुरूपिणे गुरुवायुपुरेशाय वासुदेवाय ते नमः। संसारसागरे मग्नं दीनमां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञ सर्वशास्त्रविशारद एतत् कथा प्रकाशेन मदज्ञानं विनाशय। पीताम्बरं करविराजित चक्रशङ्खं कौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। वातालयेशमनिशं हृदि भावयामि। Pranams to the Lord. Pranams to all the Mahatmas in tonight's Srimad Bhagavad Mahapuran session. Last week we have completed completely chapter 17. There's no need to do. Everything was done last week itself. This week we are starting straight away from chapter 18. We are in Canto 3. And we will try to complete chapter 18 and 19 today. Okay. So let's see. If possible, put a group message in the group if we thought that there's no class today or something. But we had mentioned in the class that anyway we'll complete the 18th chapter and whatever possible the 19th chapter. Okay, so Lalitama, we'll start with you. And Nikhilaji, you would be able to chant or you would? Okay. Okay, Lalitama, we'll start first with you. And this chapter has about 28 verses. So we will have 14 verses for you and 14 verses for you. Okay, so straight away, let's go ahead. अथाष्टादशोऽध्यायः मैत्रेय उवाच अथाष्टदशोऽध्यायः मैत्रेय आपकी बात है अष्टादशो अथाष्टादशोऽध्यायः मैत्रेय उवाच आपकी मात्रा was miss तदेव माकर्ण्य जलेश भाषितम् तदेव माकर्ण्य जलेश भाषितम् महामनास्तद्विगणय्य दुर्मदः महामनस्तद्विगणय्य दुर्मदः हरेर्विदित्वा गतिमङ्गनारदात् हरेर्विदित्वा गतिमङ्गनारदात् रसातलन्निर्विविशे त्वरान्वितः रसातलन्निर्विविशे परान्वितः ददर्श तत्राभिजितं धराधरम् तदर्श तत्राभिजितं धराधरम् प्रोन्नीयमानावनिमग्रदंष्ट्रया प्रोणीयमानावनिमग्रदंष्ट्रया पुष्णन्तमक्ष्णा स्वरुचोरुणश्रिया पुष्णन्तमक्ष्णा स्वरुचोरुणश्रिया जहास चाहो वनगोचरो मृगः जहास चाहो वनगोचरो मृगः आहैनमेह्यज्ञमहीं विमुञ्चनः आहैनमेह्यज्ञं महीं विमुञ्चनः यज्ञ आहैनमेह्यज्ञं महीं विमुञ्चनः रसौकसां विश्वसृजेयमर्पिता रसौकसां विश्वसृजेयमर्पिता न स्वस्ति यास्यस्य न याममेक्षतः न स्वस्ति यास्यस्य न याममेक्षतः दुराधमासादितसूकराकृते दुराधमासादितसूकराकृते त्वन्नः सपत्नैरभवाय किं धृतः त्वन्नः सपत्नैरभवाय किं धृतः
मायया हन्त्यसुरान् परोक्षजित् यो मायया हन्त्यसुरान् परोक्षजित् त्वां योगमाया बलमल्पपौरुषम् त्वां योगमाया बलमल्पपौरुषम् संस्थाप्य मूढप्रमृजे सुहृच्छुचः संस्थाप्य मूढ प्रमृजे सुहृच्छ्रुचः मूढप्रमृजे वित्वा संस्थाय मूढ प्रमृजे संस्थाप्य मूढ प्रमृजे सहृच्छ्रुचः सुहृत् not sarut सुहृच्छुचः सु संस्थाप्य मूढ प्रमृजे सुहृच्छ्रुचः शुचः छुचः सुहृच्छुचः सुहृच्छुचः त्वयि संस्थिते गदया शीर्णशीर्षणि त्वयि संस्थिते गदया शीर्ष्णशीर्षणि शीर्णशीर्षणि शीर्णशीर्षणि त्वयि संस्थिते गतया शीर्षशीर्षणि शीर्णशीर्षणि शीर्णशीर्षणि त्वयि संस्थिते गतया शीर्णशीर्षणि करेक्ट अस्मद्भुजच्युतया ये च तुभ्यम् अस्मद्भुजच्युतया ये च तुभ्यम् बलिं हरन्त्रिषयो ये च देवाः बलिं हरन्त्युषयो ये च देवाः स्वयं सर्वे न भविष्यन्त्यमूलाः स्वयं सर्वेण भविष्यन्त्यमूलाः स तुद्यमानोरिदुरुक्ततोमरैः सदुद्यमानोरिदुरुक्ततोमरैः दंष्ट्राग्रगाङ्गामुपलक्ष्य भीताम् दंष्ट्राग्रगाङ्गामुपलक्ष्य भीताम् तोदमृशन्निरगादम्बुमध्यात् तोदमृषन्निरगादम्बुमध्यात् निरगादम्बुमध्यात् तोदमृषन्निरगादम्बुमध्यात् ग्राहाहतः सकरेणुर्यथेभ्यः ग्राहाहतः सकरेणुर्यथेभ्यः यथेभः सौरो यथेभ्यः नो यथेभः इभा is an elephant ग्राहाहतः सकरेणुर्यथेभः ग्राहाहतः सकरेणुर्यथेभः yeah, so that ibhaha is a elephant. Tannissarantam saliladanudrutaha. तन्निस्सरन्तं सलिलादनुद्रुतः हिरण्यकेशो द्विरदै यथा झषः हिरण्यकेशोद्विरतं यथा जशः कराल झ महाप्राण करालदंष्ट्रोशनि निस्वनो ब्रवीत् करालदंष्ट्रोषणिनस्वनो ब्रवीत् ni not ni not मूर्धनि दन्तनि गतह्रियाङ्किं त्वसतां विगर्हितम् गतह्रियाङ्किं तव त्वसतां विगर्हितम् अथाष्टादशोऽध्यायः मैत्रेय उवाच तदेव माकर्ण्य जलेश भाषितम् महामनस्तद्विगणय्य दुर्मदः हरेर्विदित्वा गतिमङ्गनारदात् रसातलन्निर्विविशे त्वरान्वितः तदर्श तत्राभिजितं धराधरम् प्रोणीयमाना वनिमग्रदंश्रया मुष्णान्तमक्ष्णा स्वरुचोरुणीर्नश्रिया
जहास चाहो वनगोचरा मृगः आहैनमेह्यज्ञमहिं विमुञ्चनः रसौकसां विश्वसृजेयमर्पिता न स्वस्ति यास्यस्य न याममेक्षतः सुराधमासादितसूकराकृते तन्नः सपत्नैरभवाय किं भृतः यो मायया हन्त्यसुरान् परोक्षजित् त्वायोगमाया बलमल्पपौरुषम् संस्थाप्य मूढप्रमृजे सुहृच्छुवः शुचः संस्थाप्य मूढप्रमृजे सुहृच्छुचः त्वयि संस्थिते गतया शीर्णशीर्षणि अस्मद्भुजच्युतया ये च दुःखुभ्यम् कलिं हरन्त्युरुषयो यस्ये च देवाः स्वयं सर्वेण भविष्यन्त्यमूलाः सदुद्यमानोरिदुरक्ततोमरैः दंष्ट्राग्रहाङ्कामुपलक्ष्य भीता कोदं वृषण्निरगात्तम्बु मध्यात् ग्राहाः तत्सकरे नुर्यथेभः तन्निस्सरन्तं सलिलादनुद्रुतः हिरण्यकेशो द्विरदा यथा जषः करालदंश्रोषणिनः सरोब्रवीत् गदह्रियां किं त्वसतां विगर्हितम्. Kriya continued. Hearing the foregoing words of Varuna, the proud and vainglorious Daitya paid little heed to them. And having learned from Narada the whereabouts of Sri Hari, O dear Vidura, he hurriedly betook himself to the depths of the ocean. He saw there all victorious divine boar bearing the earth upwards on the ends of his tusks and robbing the demon of his splendor by his reddish eyes, and laughed. Oh, an amphibious beast! Turning to the Lord, he said, Come on, fool, leave the earth. The maker of the universe has entrusted her to us, the dwellers in Rasatala. You cannot escape unscathed with her before my very eyes. O vile God disguised as a boar, have you been reared by our enemies of our extermination, as you kill the Asuras by deceptive methods and conquer them while remaining invisible yourself? You possess little prowess, Yoga Maya being your only strength. Therefore, by killing you, O fool, I shall wipe the tears of my kith and kin. When you fall dead, with your skull smashed by the mace hurled by our arms, the gods and the sages who bear offerings to you will cease to be like trees without roots. Though being pierced by the shaft-like abusive words of the enemy, the Lord bore the pain, perceiving the earth on the end of his tusk, affrighted, and emerged out from the water like an elephant with his female companion assailed by an alligator. The Daitya, who had golden hair and fearful tusks, gave a chase to the Lord while he was rising out of the water. Even as an alligator would chase an elephant, and roaring like thunder said, Are you not ashamed of running away before a challenging adversary? Or there is nothing reproachful but shameless wretches. मैत्रेय उवाच तदेवमाकर्ण्य जलेश भाषितम् महामनास्तद्विगणय्य दुर्मदः हरेर्विदित्वा गतिमङ्गनारदात् रसातलन्निर्विविशे त्वरान्वितः ददर्श तत्राभिजितं धराधरं प्रोन्नीयमानावनिमग्रदंष्ट्रया मुष्णन्तमक्ष्णा स्वरुचोरुणश्रिया जहास चाहो वनगोचरो मृगः आहैनमेह्यज्ञमहीं विमुञ्चनः रसौकसां विश्वसृजेयमर्पिता न स्वस्ति यास्यस्य न याममेक्षतः सुराधमासादितसूकराकृते त्वन्नः सपत्नैरभवाय किं हृतः यो मायया हन्त्यसुरान् परोक्ष
मोक्षजित् त्वां योगमाया बलमल्पपौरुषं संस्थाप्य मूढ प्रमृजे सुहृच्छुचः त्वयि संस्तुते गदया शीर्णशीर्षणि अस्मद्भुजच्युतया ये च तुभ्यं बलिं हरन्तृषयो ये च देवाः स्वयं सर्वे न भविष्यन्त्यमूलाः स तुद्यमानोरिदुरुक्ततोमरैः दंष्ट्राग्रगाङ्गामुपलक्ष्य भीतां तोदमृशन्निरगादम्बुमध्यात् ग्राहाहतः सकरेणुर्यथेभः तन्निःसरन्तं सलिलादनुद्रुतः हिरण्यकेशोद्विरदं यथा झषः करालदं श्रोषनि निःस्वनो ब्रवीत् गतः ह्रियां किन्त्वसतां विगर्हितम् स गामुदस्तात् सलिलस्य गोचरे सगामुदस्तात् सलिलस्य गोचरे यस्य तस्या मदधात् स्वसत्त्वम् विन्यस्य तस्यामदधात् स्वसत्त्वम् अभीष्टुतो विश्वसृजा प्रसूनैः अभिष्टुतो विश्वसृजा प्रसूनैः आपूर्यमाणो विबुधैः पश्यतोरेः प्रापूर्यमाणो विबुधैः आपूर्य विसर्ग has gone प्रसूनैः sorry आपूर्यमाणो विबुधैः पश्यतोरेः परानुशक्तं तपनीयोपकल्पम् परानुशक्तं तमनीयोपकल्पम्. All your dental nakaras are becoming murdhani nakaras. Paranu, you're saying paranu. परानुशक्तं तमनीयोपकल्पम्. महागदं काञ्चन चित्रदंशम् महागदं काञ्चन चित्रदंशम् मर्माण्यभीक्ष्णं प्रतुदन्तं दुरुक्तैः मर्माण्यभीक्ष्णं प्रतुदन्तं दुरुक्तैः प्रचण्डमन्युः संस्तम्भभाषे प्रचण्डमन्युः प्रहसंस्तम्भभाषे सागामुदस्तात् सलिलस्य गोचरे विन्यस्य तस्यामदधात् स्वसत्त्वम् अभिष्टुतो विश्वसृजा प्रसूनैः आपूर्यमाणो विबुधैः पश्यतोरेः परानुशक्तं तपनीयोपकल्पम् महागदं काञ्चन चित्रदंशम् मर्माण्यभीक्ष्णं प्रतुदन्तं दुरुक्तैः प्रचण्डमन्युः प्रहसंस्तम्भभाषे. The Lord placed the earth on the surface of the water within his sight and transferred to her his own energy in the form of capacity to support herself on the water. While the enemy stood looking on, and while Brahma extolled him and the other gods rained flowers on him, the god now displayed a terrible rage and spoke, laughing to the demon, who was now close up on him, armed with mighty mace. Nay, he was adorned with golden ornaments and protected by a queer armor of gold, and had all along been cutting him to quick by his abusive words. सगामुदस्तात् सलिलस्य गोचरे विन्यस्य तस्यामदधात् स्वसत्त्वम् अभीष्टुतो विश्वसृजा प्रसूनैः आपूर्यमाणो विबुधैः पश्यतोरेः परानुशक्तं तपनीयोपकल्पम् महागदं काञ्चन चित्रदंशम् मर्माण्यभीक्ष्णं प्रतुदन्तं दुरुक्तैः प्रचण्डमन्युः प्रहसंस्तम्भभाषे. श्रीभगवानुवाच श्रीभगवानुवाच सत्यं वयं भुवनगोचरा मृगाः सत्यं वयं भुवनगोचरा मृगाः युष्मद्विधान् मृगये ग्रामसिंहान् युष्मद्विधान् मृगये ग्रामसिंहान् न मृत्युपाशैः प्रतिमुक्तस्य वीराः न मृत्युपाशैः प्रतिमुक्तस्य वीराः
विकर्थनं तव गृह्णन्त्य भद्रः विकर्थनं तव गृह्णन्त्य भद्रः भद्र भद्र नो विसर्गा विकर्थनं तव गृह्णन्त्य भद्र विकर्थनं तव गृह्णन्त्य विकथनं विकर्थनं तव गृह्णन्त्य भद्र एते वयं न्यासहरारसौकसा एते वयन्यासहरारसौकसाम् गतः ह्रियो गदया द्रावितास्ते गतह्रियो गदया द्रावितास्ते तिष्ठामहेथापि कथञ्चिदाजौ तिष्ठामहेथापि कथञ्चिदाजौ स्थेयं क्वयामो बलिनोत्पाद्य वैरम् स्थेयं क्व यामो बलिनोत्पाद्य वैरम् त्वं भद्रथाना किल यूथपाधिपः त्वं पत्रथानां किल यूथपाधिपः घटस्वनो स्वस्तय आश्वनूहः घटस्वनो स्वस्तस्य स्वस्तस्य न स्वस्तय घटस्वनो स्वस्तय आशवनूहः आश्वनूहः संस्थाप्य चास्मान् प्रमृजाश्रुस्वकानाम् संस्थाप्य चास्मान् प्रमृजाश्रुस्वकानाम् यस्वां प्रतिज्ञान्नातिपिपर्त्य सभ्यः यस्वां प्रतिज्ञां नातिपिपर्त्य सभ्यः श्रीभगवानुवाच सत्यं वयं भुवनगोचरा मृगाः युष्मद्विधान् मृगये ग्रामसिंहान् न मृत्युपाशैः प्रतिमुक्तस्य वीराः विकथनं तव गृह्णन्त्य भद्र एते वयन्यासहरारसौकसाम् गतह्रियो गतया द्रावितास्ते तिष्ठामहेथापि कथञ्चिदाजौ स्थेयं क्वयामो बलिनोत्पाद्य वैरम् त्वं पत्रथानां किल यूथमाधिपः घटस्वनो स्वस्तय आश्वनूहः संस्थाप्य चास्मान् प्रमृजाश्रुस्वकानाम् यस्वां प्रतिज्ञां नातिपिपर्त्य सभ्यः. Lord said, indeed we are wild brutes, O wretch, looking about for dogs like you. Heroes take no notice of your braggadocio, bound as you are with the cords of death. Scared away by your mace, we who have stolen the charge of the dwellers in Rasatala stand here, casting all shame to the winds. Yet, willy-nilly, we must take our stand on the battlefield, for having brought about enmity with a powerful adversary, where can we go? A leader of leaders, of foot soldiers as you are, take prompt steps to overthrow us, giving up all hitch, and wipe the tears of your kith and kin by slaying, for he does not deserve a seat in an assembly who fails to redeem his plighted word. Shri Bhagavanuvacha Satyam vayam bhovana gochara mृगाः युष्मद्विधान् मृगये ग्रामसिंहान् न मृत्युपाशैः प्रतिमुक्तस्य वीराः विकथनं तव गृह्णन्त्य भद्र एते वयं न्यासहरारसौकसाम् गतः ह्रियो गदया द्रावितास्ते तिष्ठामयेथापि कथञ्चिदाजौ स्थेयं क्वयामो बलिनोत्पाद्य वैरम् त्वं भद्रथानां किल यूथपाधिपः
घटस्वनो स्वस्तय आश्वनूहः संस्थाप्य चास्मान् प्रमृजाश्रुस्वकानाम् यस्वां प्रतिज्ञानातिपिपर्त्य सभ्यः. You can do 2 verses and then Nikhilaji can take over. Maitreya uvacha मैत्रेय उवाच सोऽधिक्षिप्तो भगवता सोऽधिक्षिप्तो भगवता लब्धश्च रुषा भृशम् प्रलब्धश्च रुषा भृशम् आजहारोल्बणं क्रोधम् आजहारोल्बणं क्रोधम् क्रीड्यमानो हिराडिव क्रीड्यमानो हिराडिव सृजन्नमर्षितश्वासान् सृजन्नमर्षितश्वासान् शकार श्वासान् मन्युप्रचलितेन्द्रियः सृजन्नमर्षितश्वासान् मन्युप्रचलितेन्द्रियः सृजन्नमर्षितश्वासान् मन्युप्रचलितेन्द्रियः आसाद्यतरसा दैत्यः आसाद्यतरसा दैत्यः गदयाभ्यहनद्धरिम् गदयाभ्यहनद्धरिम् मैत्रेयमुवाच सोऽधिक्षिप्तो भगवता प्रलब्धश्च रुषा भृशम् आजहारोल्बणं क्रोधम् क्रीड्यमानो हिराडिव सृजन्मर्षितश्वासान् मन्युप्रचलितेन्द्रियः आसाद्य तरसा दैत्यः गदयाभ्यहनद्धरिम् गदयाभ्यहनद्धरिम्. गदयाभ्यहनद्धरिम्. Correct. Nikhilaji, continue. Thank you, Laritama. Bhagavaंस्तु गदा वेगम्. Bhagavaंस्तु गदा वेगम्. You can go slow with your volume and also pitch to soothe your throat. Don't strain the throat. विसृष्टं रिपुणोरसि. विसृष्टं रिपुणोरसि. अवञ्चयत्तिरश्चीनः. अवञ्चयत्तिरश्चीनः. योगारूढ इवान्तकम्. योगारूढैवान्तकम्. पुनर्गदां स्वामादाय. पुनर्गदां स्वामादाय. भ्रामयन्तमभीक्ष्णशः. भ्रामयन्तमभीक्ष्णशः. अभ्यधावधरिक्रुद्धः. अभ्यदावद्धरिक्रुद्धः. सौरम्भाद्दष्टदच्छदम्. सौरम्भादष्टदच्छदम्. ततश्च गदया रातिम्. ततश्च गदया रातिम्. दक्षिणस्यां भ्रुवि प्रभुः. दक्षिणस्यां भ्रुवि प्रभुः. आजघ्ने स तु तां सौम्य. आजघ्ने स तु तां सौम्य. गदया कोविदोहनत्. गदया कोविदोहनत्. एवं गदाभ्यां गुर्वीभ्याम्. एवं गदाभ्यां गुर्वीभ्याम्. हर्यक्षो हरिरेव च. हर्यक्षो हरिरेव च. जिगीषया सुसंरब्धौ. औ की मात्रा. संरब्धौ. जिगीषया सुसंरब्धौ. अन्योन्यमभिजघ्नतुः. अन्योन्यमभिजघ्नतुः. You can do so much. भगवांस्तु गदायोगं विसृष्टरिपुणो. Gada yogam, no gada vegam. वेगं sorry. भगवांस्तु गदा वेगं विसृष्टौ रिपुणोरसि. अवञ्चयत्तिरसि. तिरश्चीनः. अवञ्चयत्तिरश्चीनः. योगारूढैवान्तकम्. पुनर्गदा स्वामादाय
भ्रामयन्तमभीक्ष्णशः अभ्यधावद्धरिः क्रुद्धः सौरम्भा सौरम्भादष्टदच्छदम् ततश्च गदया रातिं दक्षिणस्यां भ्रुवि प्रभुः अजाग्ने सततां सौम्य गदया कोविदोहनत् एवं गदाभ्यां हर्यक्षो हरिरेव च जिगीषया सुसंरब्धौ अन्योन्यमभिजग्नुतु जग्नतुः Correct. तयोः स्पृधोस्तिग्मं गदा हताङ्गयोः तयोः स्पृहोस्ति मगदाहताङ्गयोः Stigma gada hatangayoho. Sprudho stigma is the word. Tayo sprudho stigma gada hatangayoho. तयोः स्पृधोस्ति मगदाहताङ्गयोः शतास्रवघ्राण विवृद्धमन्वयोः मन्युवोः. मन्व्योः Not vyo. Manyuvoho. Here first then verb. Manyuvoho. मन्यवोः Correct. शतास्रवघ्राणविवृद्धमन्यवोः Manyavoha. Na ya should go to va. Manyuvoho. मन्युवोः Very tricky. Vichitra margascharatorjigishaya. विचित्रमार्गांश्चरतोर्जिगीषया व्यभादिलायामिव शुष्मिणोर्मृधः. व्यबाधिलायामिव जिष्णुनोर्मृधः शुष्मिणो. युष्मिणोर्मृधः Correct. दैत्यस्य यज्ञावयवस्य माया गृहीतवाराहतनोर्महात्मनः. दैत्यस्य यज्ञावयवस्य माया गृहीतवाराह तनोर्महात्मनः कौरव्यमह्यान् द्विषतोर्विमर्दनम्. कौरव्यमह्यान् द्विषतोर्विमर्दनम् दिदृक्षुरागादृशिभिर्वृतस्वरात्. दिदृक्षुरागादृशिभिर्वृतस्वराट् आसन्नशौण्डीरमपेतसाध्वसम्. आसन्नशौण्डीरमपेतसाध्वसम् कृतप्रतीकारमहार्यविक्रमम्. कृतप्रतीकारमहार्यविक्रमम् विलक्ष्य दैत्यं भगवान् सहस्रणीः. विलक्ष्य दैत्यं भगवान् सहस्रणीः जगादनारायणमादिसूकरम्. जगादनारायणमादिसूकरम् तयोस्पृधोस्तिग्मगदाहताङ्गयोः क्षता क्षतास्रव क्षतास्रव शतास्रवघ्राणविवृद्धमन्यवोः विचित्रमार्गांशतयोर्जिगीषया व्यभादिलायामिव शुष्मिणोर्मृधः दैत्यस्य यज्ञावयवस्य मायया गृहीतवारा हतनोर्महात्मनः कौरव्यमह्यान् द्विषतोर्विमर्दनम् दिदृक्षुरागादृशिभिर्वृतस्वराट् आसान्नशौडीरमपेतसाध्वसम् आसन्नशौडीरमपेतसाध्वसम् कृतप्रतीकारमहार्यविक्रमम् विलक्ष्य दैत्यं भगवान् सहस्रणीः जगादनारायणमादिसूकरम् Maitreya continued. Severally taunted and ridiculed by the Lord, in an angry mood, he waxed violently angry like a serpent which is being played with.
Hissing indignantly, with all his senses shaken by wrath, the Daitya quickly sprang upon Sri Hari and dealt him a blow with his mace. The Lord, however, dodged the violent blow of the mace aimed at his breast by the enemy by moving aside a little, just as an accomplished yogi would elude death. Sri Hari now waxed angry and rushed to meet the demon, who, taking up his mace again, began repeatedly to brandish it, biting his lips in rage. And then, with his mace, the Lord struck the enemy on his right eyebrow. But skilled as he was in a fight with maces, O gentle Vidura, he intercepted it with his own mace. In this way, Hiranyaksha, Haryaksha, a synonym of Hiranyaksha, and Sri Hari struck each other with their huge maces in great rage, each seeking his own victory. There was a keen rivalry between the two combatants, both of whom had sustained injuries on their body from the blows of each other's pointed mace, and grew more and more enraged at the smell of blood on their person. In their eagerness to win, they were performing maneuvers of various kinds, and their contest presented the sight of an encounter between a pair of bulls for the sake of a cow. Brahma, surrounded by sages, Marichi, and others, came there to witness the combat. O Vidura, a descendant of Kuru, of Hiranyaksha, son of Viti, and the supreme spirit who had assumed the semblance of a boar by the dint of his Maya, and who represents the various yajnas on his person, both of whom bore enmity to each other for earth's sake. When the worshipful Brahma, who was followed by thousands of sages and seers, saw that Hiranyaksha was full of manliness and devoid of fear, and returned the blows of Lord, and possessed irresistible prowess, he spoke to the Lord Narayana, the earliest both, as follows. मैत्रेय उवाच सोऽधिक्षिप्तो भगवता प्रलब्धश्चरुषाभृशम् आजहारोल्बणम् क्रोधम् क्रीड्यमानो हिराडिव सृजन्नमर्षितश्वासान् मन्युप्रचलितेन्द्रियः असाध्यतरसा दैत्यः गदयाभ्यहनद्धरिम् भगवांस्तु गदावेगम् विसृष्टम् रिपुणोरसि अवञ्चयत्तिरश्चीनः अवञ्चयत्तिरश्चीनः योगारूढैवान्तकम् पुनर्गदां स्वामादाय भ्रामयन्तमभीक्ष्णशः अभ्यधावधरिक्रुद्धः संरम्भादष्टदच्छदम् ततश्च गदया रातिम् दक्षिणस्यां भ्रुवि प्रभुः आजघ्ने स तु मां सौम्य गदया कोविदोहनत् एवं गदाभ्यां गुर्वीभ्यां हर्यक्षो हरिरेव च जिगीषया सुसंरब्धौ अन्योन्यमभिजघ्नतुः तयोस्पृधोस्तिग्मगदाहताङ्गयोः शतास्रवघ्राणविवृद्धमन्वोः विचित्रमार्गां शरतोर्जिगीषया व्यभादिलायामिव शुष्मिणोर्मृधः दैत्यस्य यज्ञावयवस्य माया गृहीतवाराहतनोर्महात्मनः कौरव्यमह्यान् विशतोर्विमर्दनम् दिदृक्षुरागादृशिभिर्वृतस्वरात् आसन्नशौण्डीरमपेतसाध्वसम् कृतप्रतीकारमहार्य विक्रमम् विलक्ष्य दैत्यम् भगवान् सहस्रणीः जगादनारायणमादिसूकरम् ब्रह्मोवाच ब्रह्मोवाच एष ते देवदेवानाम् एष ते देवदेवानाम् अङ्घ्रिमूलमुपेयुषाम् अङ्घ्रिमूलमुपेयुषाम् विप्राणां सौरभेयीणाम् विप्राणौ सौरभेयीणाम् भूतानामप्यनागसाम् भूतानामप्यनागसाम् आगस्कृद्भयकृद्दुष्कृत्
Agaskrut, Bhayakrit, Dushkrit. आगस्कृद्भयकृद्दुष्कृत् अस्मद्राध्वर अस्मद्राध्वरोऽसुरः अस्मद्राद्धवरोऽसुरः अन्वेषन्न प्रतिरथः अन्वेषन्न प्रतिरथः लोकानटति कण्टकः लोकानटति कण्टकः मैनं मायाविनन्दृप्तम् मैनं मायाविनन्दृप्तम् निरङ्कुशमसत्तमम् निरङ्कुशमसत्तमम् आक्रीडबालवद्देव आक्रीडबालवद्देव यथा शीविषमुत्थितम् यथा शीविषमुत्थितम् न यावदेष वर्धेत न यावदेष वर्धेत स्वां वेलां प्राप्य दारुणः स्वं वेलां प्राप्य दारुणः स्वां देवमायामास्थाय स्वान् देवमायामास्थाय तावज्जह्यघमच्युत तावज्जह्यघमच्युत एषा घोरतमा सन्ध्या एषा घोरतमा सन्ध्या लोकच्छम्बट्करी प्रभो लोकच्चम्पट्करी प्रभो उपसर्पति सर्वात्मन् उपसर्पति सर्वात्मन् सुराणाञ्जयमावह सुराणाञ्जयमावह अधुनैषोऽभिजिन्नाम अधुनैषोऽभिजिन्नाम योगो मौहूर्तिको ह्यगात् योगो मौहूर्तिको ह्यगात् शिवाय नस्त्वं सुहृदाम् शिवाय नस्त्वं सुहृदाम् आशु निस्तरदुस्तरम् आशु निस्तरदुस्तरम् दिष्ट्या त्वां विहितं मृत्युमयमासादितः स्वयम् दिष्ट्या त्वं विहितं मृत्युमयमासादितः स्वयम् विक्रम्यैनं मृधे हत्वा विक्रम्यैनं मृधे हत्वा लोकानाधेहि शर्मणि लोकानाधेहि शर्मणि ॐ तत्सत् इति श्रीमद्भागवते महापुराणे ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पारमहंस्यां संहितायां तृतीयस्कन्धे तृतीयस्कन्धे हिरण्याक्षवधेष्टादशोऽध्यायः हरि ओम् तत्सत् हिरण्याक्षावधिष्ठादशोऽध्यायः हरि ओम् तत्सत् ब्रह्मोवाच एष ते देवदेवानाम् अघ्रिमूलमुपेयुषां विप्राणां सौरभेयेणां भूतानामप्यनागसाम् आगस्कृद्भयकृद्दुष्कृद् अस्मा अस्मद्राद्धवरोऽसुर अस्मद्राद्धवरोऽसुरः अन्वेषन्न प्रतिरथः लोकानटितकण्टकः मैनं लोकानटति लोकानटति कण्टकः मैनं मायाविनन्दृप्तं निरङ्कुशमसत्तमम् आक्रीडबलवद्देव बालवत् आक्रीडबालवद्देव यथा शीविषमुत्थितम् न यावदेष वर्धेत स्वां वेलां प्राप्य दारुणः स्वान् देवमायामास्थाय तावज्जह्यघमच्युत एषा घोरतमा सन्ध्या लोकच्छम्बट्करी प्रभो
उपसर्पति सर्वात्मन् सुराणां जयमावह अधुनैषोभिचिन्नाम योगो योगो Mau. मौ योगो मौहूर्तिको ह्यगात् शिवाय नस्त्वं सुहृदाम् आशु निस्तरदुस्तरं दिष्ट्या त्वां विहितं मृत्युमयामासादितः स्वयं दिष्ट्या त्वां विहितं मृत्युमयामासादितः Maya. Maya, no? Maya. Mrityumaya. दिष्ट्या त्वं विहितं मृत्युमयमासादितः स्वयं विक्रमैनं मृधे हत्वा Vikramyainam. लोकानाधेहि विक्रम विक्रम्यै विक्रम्यैनं मृधे हत्वा लोकानाधेहि Vikramyainam mridhe hatva. विक्रम्यैनं मृधे हत्वा लोकानाधेहि शर्मणि ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षवधेष्टादशोऽध्यायः हरि ओं तत्सत् Before I read, Venkatesh ji, read from Brahmovacam till end. Those last verses, paragraph. You can unmute yourself. Sorry, put myself on mute. Sorry. ब्रह्मोवाच एष ते Angri Mula. Angri Mula. देवानामङ्घ्रिमूलमुपेयुषां विप्राणां सौरभेयीणां भूतानामप्यनागसाम् आघस् आघस् आघस्कृत भयकृत Nagaskrit, Bhayakrit, Dushkrit. आघस्कृत भयकृत दुष्कृत Asmadradhat Varosuraha. अस्मद्राधवरोऽसुरः अन्वेषन् प्रतिरथो Anveshanna Pratirathaha. अन्वेषन् न प्रतिरथः लोकानटति कण्टकः मैनं मायाविनं तृप्तं निरकुशमस्तमम् Nirankushama. निरङ्कुशम सत्तमम् आक्रीडबालवद्देव यथा शीविषमुत्थितम् न यावदेष वर्धेत स्वान् वेलां प्राप्य दारुणः स्वां देव मायामास्थाय तावज्जह्यघमच्युत येषां घोरतमा सन्ध्या लोक Esham, no, there is no Anuswara. Esha. एषा घोरतमा सन्ध्या लोकश्चम्भट्करी प्रभो उपसर्पति सर्वात्मन् सुराणां जय मावह अधुनैषोभिजिन्नाम योगो मौहूर्तिको ह्यगात् शिवाय नस्त्वं सुहृतामाशु Shivaya Nastvam Surudam. सुहृताम् शिवाय नस्त्वं सुहृदाम् आशु निस्तर दुस्तरम्
दृष्ट्या त्वं Not dri, विहितं only di, dishtya. धिष्ट्या त्वां विहितं मृत्युमयमासादितः स्वयं विक्रम्यैनं मृदे हत्वा लोकानादेहि शर्मणि ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारहंस्यां पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षवदेष्टादशोऽध्यायः हरि ओं तत्सत् Many places, Dha Mahaprana was missing. Like Tritiya Skandhe, that Dha Mahaprana. Hiranyaksha Vadhe, that Dha Mahaprana. And somewhere in the verses, there was one Dha that you have missed. So just be little mindful of saying Mahaprana Dha. Brahma said, having secured a boon from me, my lord, this demon is proving a constant annoyance and is not only trespassing against, but causing fear and doing injury to the gods that have sought protection in your feet, as well as to the Brahmanas, the cows, and other innocent beings, and having no rival to contend with him, goes about the spheres in search of one. Play not with him, as a child may with an enraged serpent, him who is skilled in conjuring tricks, arrogant, self-willed, and most wicked. Presiding over your own Maya, slay this sinful demon, O immortal Lord, before he grows formidable with approach of an hour which is favorable to him. The most dreadful hour of twilight, which is ruinous to the world, my Lord, is fast approaching. O soul of the universe, be pleased, therefore, to bring victory to the gods. The auspicious period, known by the name of Abhijit, which is commenced at midday, has now all but passed. Therefore, in interest of us, your friends, pray dispose of this formidable foe quickly. This fellow has luckily enough for us come on his own accord to you, his death ordained by yourself. Therefore, exhibiting your prowess, kill him in this duel and establish the worlds in peace. Thus ends the 18th discourse, forming part of the story relating to Hiranyaksha's death in Book 3 of the great and glorious Bhagavata Purana, otherwise known as Paramahamsa Samhita. ब्रह्मोवाच एष ते देवदेवानाम् अङ्घ्रिमूलमुपेयुषाम् विप्राणां सौरभेयीणा भूतानामप्यनागसाम् आगस्कृद्भयकृद्दुष्कृत् अस्मद्राद्धवरोऽसुरः अन्वेषन्न प्रतिरथः लोकानटति कण्टकः वैनं मायाविनन्दृप्तम् निरङ्कुशमसत्तमम् आक्रीडबालवद्देव यथा शीविषमुत्थितम् न यावदेष वर्धेत स्वां वेलां प्राप्य दारुणः स्वां देवमायामास्थाय तावज्जैहगमच्युत एषा घोरतमा सन्ध्या लोकच्छम्बट्करी प्रभो उपसर्पति सर्वात्मन् सुराणां जयमावह अधुनैषोऽभिजिन्नाम योगो मौहूर्तिको ह्यगात् शिवाय नस्त्वं सुहृदाम् आशु निस्तरदुस्तरम् दिष्ट्या त्वां विहितं मृत्युमयमासादितः स्वयं विक्रम्यैनं हृदे हत्वा लोकानाधेहि शर्मणि ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षवधेष्टादशोऽध्यायः हरये नमः। सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते। With his immense krupa, we have completed this chapter. We don't start the next chapter because we'll take the whole class up next and then we'll come. So
Beautiful. We thought we would easily do the next chapter. I don't know how. Some misunderstanding I had in my mind, I guess, so that we can do easily complete the chapter and do some part of the next book. So next week we join, and probably we should join little early so as to complete Sometimes it. we do 40 verses also in a day, Varshaji. Yeah, We that's do what it I very, I think the verses were big in the beginning. That's why it took all that time. Probably it's that. Maybe do we need to meet 15 minutes before to complete 30th, or maybe half an hour? I don't know. Instead of 6 o'clock, 6:30, we can meet at 6 o'clock. That means Singapore's 8:30. 8:30. Yes. Yes. 6 o'clock we'll meet so that we can attempt to complete the chapter. Okay. Next chapter is very big. It will need 2 sessions, 50 plus verses are there. So like today, 25 we would probably do. So next week, this chapter should complete. It's 38. After that, the next chapter after that. 30th we will complete. For completing that, we'll come at 6 o'clock. And then the next following chapter, we will do two parts in 2 sessions. Okay, so let's end today's session. Om Purnamadav Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavasishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Shri Krishnarpanamastu. Hari Om everyone. Today in Kerala the Ramayana month starts. The sun enter Karka Rashi. So Karkataka Masam. So in this month, people read Adhyatma Ramayana. All houses, they read Adhyatma Ramayana in this month and they complete it within this month. Then there are temples of Ramji, Lakshman, Bharat, Shatrughna. People visit that as the part of the Ramayana Masa's Yatra. And in the Ayurvedic aspect, this is the season where people undergo therapies. And Ayurveda therapies work better in Varsha Ritu, in the monsoon season, because all the Vata disease come out or express. So to reach Vata is easy. So we have to eat light, preferably some medicated kanmi and all. So those who are in Singapore can visit either Jyoti stores or this side. What is that store? On Buffalo Road, that big store. On Buffalo Road, the big grocery store. Kartika. Yeah, Kartika. So in Kartika store, if you go, you will get a Karkataka Kanni kit. So in that, the rice and so many other herbs will be there. So that is brought home and boiled and eaten. So you're eating light basically for this entire month, not eating oily, fried and all, because it's linked to the season. This season you have to eat lighter things in that sense. So happy Ramayana month to all of you. If you have Adhyatma Ramayana, read at home or Ramayana, or think of Lord Ram, or do the japa for 4 weeks. Hari Om everyone. Thank you. Thank you, Ashwini. Thank you. Hari Om.